श्रीपादवल्लभस्थों श्री दत्तान् पाहि देवादिदेवा भावग्राहीन् क्लेशहारीन् सुकीर्ते घोरात् कष्टाद्रस्तान् नमस्ते। त्वं नो माता त्वं पिता त्वदिवस्त्वं त्राता योगक्षेमकृतः सद्गुरस्त्वं भावग्राहीन् क्लेशहारीन् सुकीर्ते घोरात् कष्टाद्रस्तान् नमस्ते। त्वं सर्वस्वं प्रभो विश्वमूर्ते भावग्राहीन् क्लेशहारीन् सुकीर्ते घोरात् कष्टाद्रस्तान् नमस्ते। पापं तापं व्याधिमादिं च दैन्यं भीतिं क्लेशं त्वमहरासु त्वदन्यो त्रातारं नो वीक्ष ईशास्तजूर्ते भावग्राहीन् क्लेशहारीन् सुकीर्ते घोरात् कष्टाद्रस्तान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तदेव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहा पुनराते भावग्राहीन् क्लेशहारीन् सुकीर्ते घोरात् कष्टाद्रस्तान् नमस्ते। धर्मे प्रीतिं सन्नतिं देवभक्तिं सत्संगाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते भावग्राहीन् क्लेशहारीन् सुकीर्ते घोरात् कष्टाद्रस्तान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनो प्रपठेन्नीतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीवासुदेवानन्दविरचितम्।